అందరికీ నమస్కారం నా పేరు అక్షర పేరు పేర్వేల నేను ఇండియాలోని హైదరాబాద్లో ఉంటున్నాను ఇప్పుడు నేను శ్రీమద్ భగవద్గీతలోని ద్వాదశాధ్యాయం భక్తి యోగాని పాడుతున్నాను ముందుగా ప్రార్థనా శ్లోకం వసు चाणोरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु श्रीकृष्णं वन्दे जगद्गुरु ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ताय भक्तास्त्वां पर्युपासते ये चाप्यक्षरमौ व्यक्तन् तेषाङ्के योगवित्तमाः श्रीभगवानुवाच मय्या वेशमनोये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च कूटस्थमचलन्ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्यस्य मत्पराः अनन्येनैव योगेन मान्ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्था मय्या वेशितचेतसां मय्येव मन आधत्स्वा मयि बुद्धिन्निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वन्नसंशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जया अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्य शक्तोसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागन् ततः कुर्यतात्मवान् श्रेयो हि ज्ञानमभ्यासा ज्ञानात् ध्यानो विशिष्यते ध्यानात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारस् सन्तुष्टः सततये योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयो ो यः स च मे प्रियः अनपेक्ष शुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरि त्यागी भक्तिमान्यः प्रियः समः च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविभर्जितः तुल्यनिन्दास्तु विल्मौनि सन्तुष्टो येन केनचित् अनिकेतस्तिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदै यथोक्तं पर्युपासते श्रद्धानामत्परमा भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु एण्डिङ्ग् प्रार्थना योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरु कृष्णं वन्दे जगद्गुरु हरये नमः Hare Namaha. Hare Namaha.